नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजरव्या जातपदयानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयरे च नमो